హలో హలో భక్తులందరికీ ఒక మనవి, దయచేసి అందరూ కూడా వారి వారి ప్రదేశాల్లో కూర్చోవలసిందిగా మనవి. దీపాలు వెలిగించడానికి వచ్చిన భక్తులందరూ కూడా వారి వారి ప్రదేశాల్లో కూర్చుంటే ఈరోజు కార్యక్రమం ప్రారంభమవుతుంది. ఓం శ్రీ గురుభ్యో నమః. హరిః ఓం. ఆశుష్షుషానో వృషభో నయుద్భో ఘనాఘనః శోభనశ్చరుషనేనాం సంక్రందనో నిమిష ఏకవీరः శతగుంసేన అజయత్సాకమింద్రः సంక్రందనేన నిమిషేన జిష్ణునా యోత్కారేణ దుశ్చవనేన ధృష్టునా తదింద్రేణ జయత తత్సహధ్వం యుధో నరైషు హస్తేన వృష్ణः సయిషు హస్తైः సనిషంగిభిర్వశే సగ్స్రష్టా సయుధ ఇంద్రో గణేన సకోసృష్టజిత్సోమపాబాహుషర్ధ్యోర్ధ్వధన్వా ప్రతిహితాభిరస్తాద్ బృహస్పతే పరిదీయా రథేన రక్షోహామిత్రాగో అపబాధమానః ప్రభంజన్ సేనా ప్రమృణో యుధా జయన్నస్మాకమేధ్య వితారధానాం గోత్రభిదం గోవిదం వజ్రబాహుంజయంతమజ్మ ప్రమృణంతమోజసా ఇమగుంసజాతానువీరయధ్వమింద్రగుంసఖాయో నొసగుంరబధ్వం బలవిజ్ఞాయస్థవిరః ప్రవీరः సహస్వాన్ వాజీ సహమానవుగ్రః అభివీరో అభిసత్వాసహోజా జైత్రమింద్రరథమాతిష్ఠ గోవితో అభిగోత్రాని సహసా గాహమానో దాయో వీరः శతమన్యురింద్రः దుశ్చవనః పృతనాషాఢయుధ్యోస్మాకగుంసేన అవతు ప్రయుత్సో ఇంద్ర ఆసాన్నేతా బృహస్పతిర్దక్షిణా యజ్ఞః పురయేతు సోమః దివసేనానామభివంజతేనాంజయంతేనాం మరుతో యంత్వగ్రే ఇంద్రస్య వృష్ణో వరుణస్య రాజ్ఞ ఆదిత్యానాం మరుతగుంషర్ధ ఉగ్రో మహామనసాం భువనచ్యవానాం ఘోషో దేవానాం జయతాముదస్థాత్ అస్మాకమింద్రः సమృదేషు ధ్వజేష్వస్మాకం యా ఇషవస్తాజయంతో అస్మాకం వీర ఉత్తరే భవంత్వస్మాను దేవా అవతాహవేషు ఉద్ధర్షయమఘవన్నాయుధాన్యుత్సత్వనాం మామకానాం మహాగుంసి ఉద్వృత్రహనువాజినాం వాజినాన్యుద్రధానాం జయతామేతు ఘోషః
उपप्रेतजयता नरस्थिरावः सन्तु बाहवः इन्द्रो वः शर्म यच्छत्वना धृस्या यथा तथा अवसृष्टा परापतशरव्ये ब्रह्मसगुंषिता गच्छामित्रान् प्रविशमैषां कञ्चनोच्छिषः मर्माणि ते वर्मभिश्चादयामि सोमस्वा राजामृतेनाभिवस्ताम् उरोर्वरीयो वरिवस्ते अस्तु जयन्तम् त्वामनुमदन्तु देवाः यत्र बाणाः सम्पतन्ति कुमारा विशिखा इव इन्द्रो नस्तत्र वृत्रः विश्वाः शर्म यच्छतो असुरा न जयन्तदप्रतिरथस्य प्रतिरथत्वं यदप्रतिरथं द्वितीयो होतान्वाः प्रत्येवते न यजमानो भ्रातृव्याञ्जयत्यथो अनभिजितमेवाभिजयति चर्चुं भवति दशाक्षरा विराट् विराजेमो लोको विधृतामनयोर्लोकयोर्विधृत्याधो दशाक्षरा विराडन्नं विराट् विराज्येवान्नाद्ये प्रतिष्ठत्य सदिव वा अन्तरिक्षमन्तरिक्षमिवाग्नेध्रमाग्नेध्रे प्रतिपूरुषमेककपालान् निर्वपति जाता एव प्रजा रुद्रान् निरवदयते एकमतिरिक्तो जनिष्यमाना एव प्रजा रुद्रान् निरवदयते एककपाला भवन्ति एकथैव रुद्रन् निरवदयते नाभिघारयति यदभिघारयेदो अन्तरवचारिणगो रुद्रं कुर्यात् एकोल्मुखेन यन्ति तद्धि रुद्रस्य भागधेयो इमां दिशयन्ति एषा वै रुद्रस्य दिगो स्वायामेव दिशि रुद्रं निरवदयते रुद्रो वा अपशुकायाहुत्यैनातिष्ठता असौ ते पशुरिति निर्दिशेद्यन्विष्यात् यमेव द्वेष्टि तमस्मै पशुन्निर्दिशति यदि न द्विष्यात् आखुस्ते पशुरिति ब्रूयात् न ग्राम्यान् पशून् हिनस्ति नारण्यान् चतुष्पथे जुहोति एष वाग्नीनां पट्बीषो नाम अग्निवच्चैव जुहोति मध्यमेन पर्णेन जुहोति श्रुघ्येषा अथो खलु अन्तमेनैव होतव्यम् अन्तत एव रुद्रन् निरवदयते एष ते रुद्रभागः सहस्वस्राम्बिकयेत्याह शरद्वा अस्याम्बिका स्वसा तया वा एष हिनस्ति यगो हिनस्ति तयैवेनगो सह शमयति भेषजङ्गवैत्याः यावन्त एव ग्राम्याः पशवः तेभ्यो भेषजङ्गरोति अवाम्ब रुद्रमतिमहेत्याः आशिषमेवैतामाशास्ते त्र्यम्बकं यजामह इत्याह मृत्योर्मुक्षेयमामृतादिति वा वैतदाः उत्किरन्ति भगस्य लेप्सन्ते मोदे कृत्वा सजन्ते यथा जनौ यते वसङ्करोति तादृगेव ततो एष ते रुद्रभाग इत्याह निरवत्यै अप्रतीक्षमायन्ते अपः परिषिञ्चते रुद्रस्यान्तर्हित्यै प्रवाहेतेऽस्माल्लोकाच्छ्यवन्ते ये त्र्यम्बकैश्चरन्ति आदित्यं चरुं पुनरेत्यनिर्वपति इयं वादितिः अस्यामेव प्रतितिष्ठन्ति बिभ्राट् बृहद्विपदु सौम्यं मध्वायुर्दधज्जिग् वविहृतो वातजोतो यो अभिरक्षतित्मना प्रजाः पुपोष पुरुधा विराजते त्वमग्ने रुद्रो असुरो महो दिवस्त्वगुंशर्धो मारुतं रक्षयेषजे त्वं वातैररुणैर्यासि शङ्गयस्त्वं पोषा विदधः पासिनोत्मना आवो राजानमध्वरस्य रुद्रगुंहोदारगुंसत्ययजगुंरोदस्योः अग्निं पुरातन यत्नो रचित्ताद्धिरण्यरोपमवसे कृणध्वा अग्निरोहतानि ससादायजीयानपस्थे मातुः सुरबाहुलोके युवा कविः पुरनिष्ठः तावाधर्ता पृष्ठेन मुतमध्ययुद्धः साध्वेमकर्देव वेतिन्नो अद्य जिह्वामविदामगुह्याम् स आयुरागात् सुरभिर्वसानो भद्रामकर्देव होतिन्नो अद्य
अक्रन्दनग्निस्तनयन्निवद्योः क्षामारेरिहद्वेरुधः समञ्जन् सत्योजज्ञानो विहेमिद्ध अक्षदारोदसे भानुना भाच्युन्दः त्वेमसो निपर्वरेणः दर्दोषावस्तरेरिरे यज्ञयासः क्षामेव विश्वा भुवनानि यस्मिन् सगुणो भगानि दधिरे पावके त्वभ्यन्ताङ्गिरस्तमविश्वा सोक्षदयः पृथको अग्ने कामाय ये मिरे अस्यामतं काममग्ने तवोत्यस्याम रयगुरैव स्ववेरो अस्यामवाजमभिवाजयन्तो ज्यामद्युम्नमजराचरन्ते श्रेष्ठयविष्ठभारताग्ने द्युमन्तमाभरा वसो पुरस्पृहगुरयं सश्विदानस्तन्यतो रोचनस्थाभिर्नानदद्भिर्यविष्ठः यः पावकः पुरतमः पुरोनि पृथोऽन्यग्निर्णयाति भर्वन्नो आयुष्टे विश्वतो तदधयमग्निर्वरेण्यः पुनस्ते प्राण आयति परायक्ष्मगो सुवामिते आयुर्दाग्ने हविषोजुषानो घृतप्रदेको घृतयो निरेधि घृतम्बे त्वा मधुजारगव्योऽपि देवपुत्रमभिरक्षतादिमो तस्मै ते प्रतिहर्यते जातवेदो विचर्षणे अग्ने काममिसुष्टितिम् दिवस्परि प्रथमं जग्ने अग्निरस्मद्वितीयं परिजातवेदाः तृतीयमप्सुनृमनाजस्रमिन्धान एनं जरते स्वाधीः शुचिः पावकवन्योऽग्ने बृहद्विरोचसे त्वं घृतेभिराहुतः वृषानो रुक्मउर्व्याव्यद्यो दुर्मर्षमायुश्रिये रुचानः अग्निरमृतो अभवद्वयोभिर्यदे नन्द्यो रजनयत् सुरेदाः आयदिशे नृपतिं तेजा नक्षुचिरेतो निषक्तन्द्योरभिके अग्निश्रद्धमनवद्यं युवानग्गुस्वाधयं जनयत्सोदयच्च सदेजीयसा मनसा त्वोत उत शिक्षस्व पत्यस्य शिक्षोः अग्नेरायो नृतमस्य प्रभोतो भूयामते सुष्टुतयश्च वस्वः अग्ने सहन्तमाभरद्युम्नस्य प्रासहारयो विश्वायश्चर्षणेरभ्यासावाजेषु सासहतो तमग्ने पृतनासः रयिगुं सहस्वाभरा त्वगुं हि सत्यो अद्भुतो दाता वाजस्य गोमदः वक्षान्नाय वशान्नाय सोमपृष्ठाय वेधसे सोमयेर्विधेमाग्नये मद्माहि सोनो अस्यत्मसत्वा चक्रे अग्निर्जनुषाजुमान्नो सत्वन्न ऊर्जसन ऊर्जन् धाराजे वजेरवृकेक्षेष्यन्दः अग्नायोगं सिपवसा सवर्जमिषञ्जनः आरे बाधस्वदुच्छना अग्ने पवस्वस्वपा अस्मे वर्चस्वीर्यो दधत्पोषको रयं मयि अग्ने पावकरोचिषा मन्द्रया देव जिह्वया आदेवान् वक्षयक्षजा स नः पावकदे दिवाग्ने देवागो इहावः उपयज्ञगो हविश्चनः अग्ने शुचिव्रततमशुचिर्विप्रशुचिः कविः शुचिरोचदाहुतः उदग्ने शुचयस्तमशुक्राभ्राजुन्दयीरते तव ज्योतिगुश्चर्चयः ॐ त्वमग्ने रुद्रो असुरो महोदेवः त्वगुं शर्धो मारुतं वृक्ष ईशिषे त्वं वातेररुणैर्याशुषङ्गयः त्वं पोषा विधुतः पासिनोत्मना अग्निमीले पुरोहितो यज्ञस्य देवमृत्विजो होतारो रत्नधातमो इषे त्वोर्जेत्वा वायवस्थो वायवस्थदेवो वत्सविदा प्रार्पयतु श्रेष्ठतमाय कर्मण आप्यायध्वमग्निया देव भागमोर्जस्वते पयस्वते प्रजावते रणमेवायक्ष्मामावस्तेन एष तमाघजगुंसो रुद्रस्य हेतिः परिववृणक्तो गोपदौ स्याद भक्वेर्यजमानस्य पशोन् पाहि अग्न आयाहि वेदये गृणानो हव्यदादये निहोदा सत्स्य बर्हिषे एतत्सामगायन्नास्ते हा ओहा ओहा ओ अहमन्नमहमन्नमहमन्नो अहमन्नादो हमन्नादः
गुश्लोककृदो अहमस्मि प्रथमजारतस्य पूर्वं देवेभ्यो अमृतस्य नायि यो मा ददाति स देवमा वाह अहमन्नमन्नमदन्तमाद्मे अहं विश्वं भुवनमभ्यभवां सुवर्णज्योतिः य एवं वेद ॐ शन्नो देवीरभिश्रय आपो भवन्तु वेदये शंयोरभिश्रवन्तु नः सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 तत्सतो।